कोटि सहस्राणि लक्षकोटि शतानि च तज्जपाल्लभते पुण्यं नरो रुद्राक्षधारणात् रुद्राक्षाणां तु भद्राक्ष धानास्यान्महाफलं धात्रे फलप्रमाणं यच्छश्चामेतत् उदाहृतं बदरिफलमात्रं तु प्रचते मध्यमं बुधे अधमं चन्मात्रं स्यात् प्रतिज्ञेसामयोदिता ब्राह्मणा क्षत्रिया वैश्या शूद्राश्चेदिशिभागया वृक्षा जाता पृथिव्यां तु तज्जातीया सुभाक्षका श्वेतास्तु ब्राह्मणा ज्ञेया क्षत्रिया रक्तवर्णका पीता वैश्यास्तु विज्ञेया कृष्णा शूद्रा प्रकृतिता ब्राह्मणो बिभ्रेयात् श्वेतान् रक्तान् राजातु धारयेत् पीतान् वैश्यश्च बिभ्रेयात् कृष्णान् शूद्रस्तु धारयेत् समास्निग्धा स्निग्धादिधास्तद्वत् कण्टके संयुता शुभा प्रमेदष्टाच्छन्नभिन्नान् कण्टके रहितांस्तथा पर्णयुक्तानावृतांश्च सर्वरुद्राक्षांस्तु वर्जयेत् स्वयमेव विदद्वारो रुद्राक्षस्यादिहुत्तमः यत्तु पौरुषयत्नेन कृतं भवेत् समानसिग्धान् दृढान् वृत्तान् थौमसूत्रेण धारयेत् सर्वगात्रेषु साम्येन समानातिविचक्षणा यदि लेखाभा यत्र लेखा प्रतिष्ठते तदक्षमुत्तमं विद्यात् सधार्यः शिवपूजके शिखायामेकरुद्राक्षं त्रिंशद्वै शिरसा वहे सर्त्रिंशच्चकले धार्या बहवो षोडश मणिबन्धे द्वादशाक्षान्स्कन्धे पञ्चाशतं भवेत् अष्टोदरशतमालोपवीतं च प्रकल्पयेत् द्विसरं वापि बिभ्रयात् कण्ठदेशतः कुण्डले मुकुटे चैव कर्णिकाः केषु च केयूरे कटके चैव कुक्षिवंशे तथैव च सुप्ते पीते सर्वकालं रुद्राक्षं धारयन् नरः 300 प्रथमं 50 मध्यम् उच्यते सहस्रमुत्तमं प्रोक्तं चैवं भेदेन धारयेत् शिरसि सानमन्त्रेण करणे तत्पुरुषेण च अघोरेण ललाटे तु तेनैव हृदयेऽपि च अघोरबीजमन्त्रेण कटयोर्धारयेत् पुनः 50 वामदेवेन सोदरे पञ्चब्रह्मभिरङ्गैश्चाप्येवं रुद्राक्षधारणं कथितान् मूलमन्त्रेण सर्वानक्षांसु धारयेत् एकवक्त्रसूद्राक्ष परतत्त्वप्रकाशकः परतत्त्वधारणाच्च जायते तत्प्रकाशनं द्विभक्तस्तु मुनिश्रेष्ठ अर्धनारीश्वरो भवेत् धारणात् अर्धनारी च प्रीयते तस्य नित्यशः त्रिभक्तस्तु नरः साक्षात् स्त्रीहत्यां दहति जनात् त्रिमुखस्य रुद्राक्षः अपि अग्नित्रयरूपकः तद्धारणाच्च हुतभक्तस्य तुष्यति नित्यशः चतुर्मुखस्तु रुद्राक्ष पितामहस्वरूपका तद्धारणान् महाश्रीमान् महदारोग्यमुत्तमं महति ज्ञानसम्पत्ति शुद्धये धारयन् नरः पञ्चमुखस्तु रुद्राक्ष पञ्चब्रह्मस्वरूपकः तस्य धारणमात्रेण सन्तुष्यति महेश्वरः सर्वभक्तस्य रुद्राक्ष कार्तिकेयाधिदेवतः विनायकं चापि देवं परावदन्ति मनीषिणः सप्तभक्तस्तु रुद्राक्ष सप्तमात्राधिदेवता सप्तासु देवतश्चैव मुनिसप्तकदेवता तद्धारणान् महाश्रेष्ठान् महदारोग्यमुत्तमं महति ज्ञानसम्पत्ति शुचिर्वै धारयन् नरः अष्टभक्तस्तु रुद्राक्षः अपि अष्टमात्राधिदेवता वसवष्टकप्रीतिकरो गङ्गाप्रीतिकरः शुभः तद्धारणादिमे प्रीता भवेयुः सत्यवादिनः नवभक्तस्तु रुद्राक्षौ यमदेवोदाहृतः तद्धारणाद्यं भयं न भवत्येव सर्वदा दशभक्तस्तु रुद्राक्षो दश सा देवदस्मृतः दशा सा प्रीतिजनको धारणेन तु संशयः एकादशमुखस्तक्षो रुद्रेकादश देवता तस्मिन्द्रदेवतं चाहुः सदा सघ्यविवर्धनं रुद्राक्षो द्वादशमुखो महाविष्णुस्वरूपका द्वादशादित्यदेवश्च विभर्देभिः तद्वरः त्रयोदशमुखश्चाक्षात् गामदा सिद्धिदा शुभः यस्य धारणमात्रेण कामदेव प्रसीदति चतुर्दशमुखश्चाक्षो रुद्रनेत्रसमुद्भवः सर्वव्याधिहरश्चैव सर्वरोग्यप्रदायकः मद्यं मांसं चलसोनं पलाण्डं शीघ्रमेव च सरसमादिकं विद्वाराहं
भक्षणे वर्धयतः ग्रहणे विषुवे चैव संक्रमे द्वयने तथा दर्शे च पुनर्विनाशे च त्रिनेषु सस्वभिः रुद्राक्षधारणा सद्य सर्वपापे विमुच्यते। जय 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 श्रीमद्देवी भागवत महापुराणाष्टादश साहस्र्यां संहितायाम् एकादशस्कन्धे